श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपमेतत्सर्वं जगदेतद्विवर्तते। श्रीगुरुभ्यो नमः। भूषणसारः सुबर्थनिर्णयः। एतावत्पर्यन्तं विभक्तीनां आश्रयः अर्थः इति पक्षः निरूपितः। आश्रयः इत्युक्ते अथवा द्रव्यमिति अस्तु, धर्मी अस्तु। विभक्तीनां धर्मी एव अर्थः इति पक्षः प्रथमं निरूपितः। तदनन्तरम् अथवा शक्तिः अपि विभक्तीनाम् अर्थः अस्तु इति पक्षः उपस्थापितः। शक्तिः नाम धर्मः। तत्र किं प्रमाणम् इति चेत् दर्शयति। सप्तमी पंचम्यो कारकमध्ये इति सूत्रे शक्तिः कारकम् इति पक्षस्य भाष्ये दर्शनात्। यदि द्वितीया विभक्तिः प्रयुज्यते तर्हि द्वितीयायाः कर्मत्वम् अर्थः, तृतीयायाः करणत्वम् अर्थः। एवं शक्तिः विभक्त्यर्थत्वेन ग्राह्या। विभक्त्यर्थः शक्तिः इति ग्राह्यम्। तत्र किं प्रमाणम् इत्युक्ते अस्मिन् सूत्रे भाष्ये शक्तिः कारकम् इति एकः पक्षः दर्शितः। अतः तं भाष्य निर्देशम् अनुसृत्य अयं पक्षः स्वीकृतः इति वदति। समाप्तं। शक्तिः कारकम् इति एकः पक्षः इति समाप्तं। तदनन्तरम् एवञ्च देवदत्तस्य गौः ब्राह्मणाय गेहात् गंगायां हस्तेन मया दीयते। अत्र सर्वत्र कर्तरि तृतीया करणे तृतीया इति तृतीया द्वय विषये विचारः कृतः। प्रथमा विषये विचारः न कृतः। कर्तरि या प्रथमा, अतः कर्मणि प्रयोगः उदाहरणत्वेन स्वीकृतः। मया दीयते कर्तृकारकं, कर्तरि तृतीया विद्यते। किं दीयते? कर्माकांक्षायां गौः दीयते। केन दीयते? कर्णाकांक्षायां हस्तेन दीयते। कस्मै दीयते इति सम्प्रदानाकांक्षायां ब्राह्मणाय दीयते। कस्मात् दीयते इत्युक्ते गेहात् इति अपादान विवक्षायां गेहात् इति पदं। कस्य गौः इति देवदत्तस्य इति उत्तरं। कस्मिन् दीयते, कस्यां दीयते इत्यस्य किं? गंगायां दीयते। अधिकरणविवक्षा, अधिकरणजिज्ञासायां गंगायाम् इति एवम् अन्वयः। मया गौः हस्तेन देवदत्तस्य मया देवदत्तस्य गौः इति भवतु। मया देवदत्तस्य गौः हस्तेन ब्राह्मणाय गृहात् गंगायां दीयते इत्येव। वस्तुतः दीयते इति धातुः प्रयुज्यते किल, तस्य कः अर्थः? विभागानुकूलव्यापारः इति स्वीक्रियतां। विभागानुकूलव्यापारः वा तन्न त्यागानुकूलव्यापारः इति स्वीक्रियतां। किं? त्यागानुकूलव्यापारः। त्यागः नाम किं रूपः? त्यागः स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वापादनम् इति एतादृश इति इदमेव त्यागः इति स्वीक्रियताम्। स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वापादनम् इति विद्यते किल, तदेव त्यागः। तादृशत्यागानुकूलः कश्चन व्यापारः। एवञ्च दानेन किं भवति? स्वस्वत्वं गवि विद्यमानं स्वस्वत्वं, स्वनिरूपितस्वत्वं निवर्तते, परस्वत्वापादनं तत्र भवति। तदनुकूलः अस्ति व्यापारः। जलनिक्षेपः, हिरण्यगर्भगर्भस्थम् इत्येवं मन्त्रपठनं, दक्षिणाताम्बूलादिभिः सह तस्य दानम् इत्येतत् सर्वं व्यापारत्वेन स्वीक्रियते।
भवतु। एवं च एतादृशफलस्य आश्रयः कः इत्युक्ते गौः एव। व्यापारस्य आश्रयः मया इत्यत्र अस्मच्छब्दवाच्यः व्यापारस्य आश्रयः। परन्तु गेहादिति अपादानं कथम् अत्र प्रसक्तं? यदि अपादानं प्रयुज्यते, अपादानं कुत्र प्रसक्तं भवति इत्युक्ते यत्र विभागः अस्ति तत्र एव। धात्वर्थत्वेन यदि विभागः विद्यते तदानीमेव अपादानस्य प्रसक्तिः विद्यते। ध्रुवमपाये पादानम् अपाये सति विश्लेषे सति विभागे सति सति विभागे यत् ध्रुवं विद्यते तद् अपादानम् इति वक्तव्यम्। इदानीं दीयते इत्यत्र दाधातोः विभागः अर्थः नास्ति किल। तर्हि गेहात् इत्यस्य कथं प्रयोगः इत्युक्ते तदर्थं कौण्डभट्टः किं करोति, दाधातोः प्रकृते न केवलं त्यागानुकूलः व्यापारः अर्थः अपि तु विभागजनकः इत्यपि अर्थः। किं? विभागजनकः। विभागजनकः त्यागानुकूलः व्यापारः इति स्वीक्रियताम्। एवञ्च वस्तुतः एकेन व्यापारेण विभागः अपि भवति, त्यागः अपि भवति। विभागजनकोऽयं व्यापारः त्यागजनकोऽयं व्यापारः समानः। परन्तु तत्र प्रधानं मुख्यं फलं किं स्वीक्रियते इत्युक्ते त्यागः एव। अतः त्यागरूपस्य फलस्य आश्रयत्वात् गौः कर्मकारकं भवति, विभागः भवति। एवञ्च विभागजनकः इत्युक्तत्वात् विभागप्रतीतिः अस्ति। सति विभागे ध्रुवम् अस्ति गेहम् इति कारणात् तस्य अपादानत्वम्। तर्हि अत्र कथं शाब्दबोधः इत्युक्ते सः वदति देवदत्तसम्बन्धी या गौः, गौः कथं विद्यते? देवदत्तस्य गौः, देवदत्तस्य सम्बन्धिनी या गौः तदभिन्न आश्रयकत्यागानुकूलः, तदभिन्न आश्रयकः। गौः अन्या आश्रयः अन्यः इति न। आश्रयरूपस्य अर्थस्य कथं प्राप्तिः इत्युक्ते दीयते। दीयते इत्यत्र ते इति तिङ् प्रत्ययः प्रयुज्यते। आश्रये तु तिङ्स्मृताः। एवञ्च तिङ् प्रत्ययस्य आश्रयसामान्यमर्थः। आश्रयविशेषः कः इत्युक्ते गौः। कस्य आश्रयः इत्युक्ते फलस्य। फलं प्रकृते किं रूपम् इत्युक्ते त्यागरूपं भवति। एवञ्च देवदत्त अभिन्नः यः आश्रयः सः एव कस्य आश्रयः भवति? फलस्य आश्रयः भवति, त्यागरूपस्य फलस्य। गौः ओ देवदत्त इति उक्तं वा? भवतु सा भवतु। तत्र गौः विद्यते किल, गवाभिन्न आश्रयकः यः त्यागः तादृशत्यागानुकूलः विद्यते अयं व्यापारः। देवदत्तसम्बन्धिनी या गौः तदभिन्न आश्रयक त्यागानुकूलः। तदभिन्न आश्रयकः कः? त्यागः। तादृशत्यागानुकूलः अस्ति व्यापारः। पुनः कथमस्ति? ब्राह्मण उद्देश्यकः। ब्राह्मणाय ब्राह्मणप्रकृतिभागात् ब्राह्मणरूपस्य अर्थस्य प्राप्तिः, ङे इति प्रत्ययात् आश्रयरूपस्य अर्थस्य प्राप्तिः। एवञ्च ब्राह्मण आश्रयकः अयं व्यापारः। गेहात् गेह अपादानकः व्यापारः। गेह अपादानकः इति वक्तव्ये गेहनिष्ठविभागजनकः इति विद्यते। एवञ्च अपादानशब्दे वस्तुतः अत्र किम् उक्तं? पञ्चम्याः विभागः अर्थः इति उक्तं किल। पञ्चम्याः तत् मनसि निधाय सम्यक् ज्ञेयं। गेह अपादानकः इत्यपि वक्तुं शक्यते। सः एकः मार्गः। इदानीम् अस्यां कारिकायां किम् उक्तं? पञ्चम्याः विभागः अर्थः इति उक्तं किल, अवधिः विभागः इति उक्तं किल। अतः तादृश बोधविशिष्टः पञ्चम्याः विभागः अर्थः इति एतादृश अर्थं स्मारयितुं
एवं प्रयोगः क्रियते अथवा गवापादानकः इत्यपि वक्तुं शक्यते। इदानीं गोनिष्ठविभागजनकः इति अथवा गोनिष्ठविभागकः इति स्वीक्रियताम्। विभागपर्यन्तं केन विभागरूपः अर्थः केन प्राप्यते? पञ्चम्या प्राप्यते। स च विभागः गेहात् इति वदति। गेहात् इति पञ्चम्याः विभागः प्राप्यते, विभागरूपः अर्थः। तत्र प्रकृतिः का इत्युक्ते गेह इति। एवञ्च गेहनिष्ठविभागः व्यापारस्य मुख्यविशेष्यत्वात् गेहनिष्ठविभागकः विभागकः इति कथनात् स्पष्टं कथं विभागजनकः। गेहनिष्ठविभागजनकः गङ्गाधिकरणकः हस्तकरणकः मनिष्ठो व्यापारः इति बोधः। एवं च इति उक्तम्। अयं सर्वोऽपि पक्षः इदानीम् इदं विवरणं प्रथमपक्षम् अवलम्ब्य एव, शक्तिः कारकम् इति पक्षम् अवलम्ब्य न। शक्तिः कारकम् इत्युक्ते अन्यथा एव वक्तव्यं। यतः अत्र सर्वत्र अपादानं करणम् अधिकरणम् इत्येवमेव शब्दाः प्रयुक्ताः। अपादानत्व करणत्व इत्येवं शब्दाः न प्रयुक्ताः। एवञ्च प्रथमपक्षम् आश्रयो आश्रयः अवधिः उद्देश्यः सम्बन्धः इति चत्वारः अर्थाः निर्दिष्टाः किल। तान् अर्थान् तान् निर्देशान् मनसि निधाय एवं शाब्दबोधः प्रदर्शितः प्रथमपक्षम् अवलम्ब्य इति ज्ञेयम्। अवगतं वा? एवञ्च देवदत्तस्य गौः ब्राह्मणाय गेहात् गङ्गायां हस्तेन मया दीयते इत्यत्र देवदत्तसम्बन्धिनी या गौः तद्भिन्नाश्रयकत्यागानुकूलो ब्राह्मणोद्देश्यको गेहनिष्ठविभागजनको गङ्गाधिकरणको हस्तकरणको मनिष्ठो व्यापारः इति बोधः। पश्यतु, कौण्डभट्टः ग्रन्थकर्ता। अयं प्रयोगः तावत् कर्मणि प्रयोगः। कर्मणि प्रयोगेपि व्यापारः एव मुख्यं विद्यते, व्यापारः एव मुख्यः विद्यते। एवञ्च प्रयोगः यथा कथञ्चित् भवतु तथापि उभयत्र व्यापारः एव प्रधानः इति पक्षः। यथा यथम् उक्तप्रकारेण अत्र मानम् उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषयतायां लक्षणा इति बह्वाक्कुलं वदतः नैयायिकादीन् प्रत्याह सुपां कर्मेति। तत्र कारिकायां विद्यते सुपां कर्मेति विद्यते, सुपां कर्मेति भाष्यतः इति वदति किल। अत्र नैयायिकाः किं वदन्ति इत्युक्ते द्वितीयायाः विषयतायां लक्षणा इति। घटं जानाति इत्यादौ ते किं वदन्ति, घटविषयकज्ञानम् इति वदन्ति। वस्तुतः घटकर्मकज्ञानम् इति किल वक्तव्यं। यतः द्वितीयायाः कर्म अर्थः इत्येव उक्तं। शक्तिः कारकम् इति पक्षे द्वितीयायाः कर्मत्वम् अर्थः इति भवतु नाम, परन्तु द्वितीयायाः विषयः अर्थः इति कुत्रापि नोक्तं। ते किं वदन्ति, घटविषयक इति वदन्ति। तत् कथं भवतां मते एवं शाब्दबोधः इति पृष्टे ते किं वदन्ति, तत्र लक्षणा द्वितीयायाः विषयतायां द्वितीया लक्षणया विषयरूपम् अर्थं बोधयति। यथा वा गङ्गाशब्दः लक्षणया तीररूपं पदार्थं बोधयति तद्वत् इति ते वदन्ति। परन्तु तथा न इति तान् निराकर्तुं भाष्यपङ्क्तिं प्रदर्शयति। अत्र मानोपदर्शयन् अत्र इत्युक्ते किं, एतेषु अर्थेषु विभक्तिप्रत्ययाः शक्ताः इति विषये मानं प्रमाणम् उपदर्शयति। उपदर्शयन् घटं जानाति इत्यादौ द्वितीयायाः विषयतायां लक्षणा इति के वदन्ति, नैयायिकाः वदन्ति। कथं वदन्ति, बह्वाकुलं वदन्ति। பஹ்வாகுலம் டார் ரொம்ப ஆஹா ஓஹோன்னு பெருசாக பேசின்னு இருக்கான் அவன். ரொம்ப ஆமாம், ஆக்குலஹா அப்படின்னா ரொம்ப கலங்கி போய் பேசுறது. அதீவ வியாபிருத்தா கேனச்சித் விஷயேன புத்தௌ அதீவ வியாபிருத்தா யா வித்தியதே சஹ ஆக்குலஹா சமாக்குலஹா, கதி கலங்கி போயிட்டான். என்ன ஒரு நிமிஷம் அப்படி ஸ்டன் ஆகிட்டோன்றோம். அதே மாதிரி பஹ்வாக்குலம் வததா
कः वदतः कौन नैयायिकादीन् प्रत्याह सुपां कर्मेति किं सुपां कर्मेति प्रतीकग्रहणं कस्य प्रतीकस्य ग्रहणम् इत्युक्ते अयं भावः सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति वार्तिकतद्भाष्याभ्यां कर्मादेः वाच्यतायाः तन्नियमस्य च लाभः एवं वार्तिकमस्ति तत्र भाष्यमपि अस्ति एवञ्च एतस्मात् वार्तिकप्रमाणात् भाष्यप्रमाणात् च किं निश्चीयते कर्मादेः वाच्यतायाः कर्मादीनि वाच्यानि कर्मादिषु वाच्यत्वम् अस्ति विभक्तिप्रत्ययानां वाच्याः अर्थाः कर्मादयः एव इति लभ्यते कस्मात् एताभ्यां प्रमाणाभ्यां लभ्यते न केवलम् एवं नियमोऽपि लभ्यते विभक्तिप्रत्ययानां कर्मादयः वाच्याः इति लभ्यते तत्र नियमः अपि आभ्यां प्रमाणाभ्यां लभ्यते वार्तिकतद्भाष्याभ्यां कर्मादेः वाच्यतायाः तन्नियमस्य च लाभः तथा हि किं तत् नियमः इति सौजसमौट कर्मणि द्वितीया इति पश्यतु विभक्तिप्रत्ययाः कति सन्ति इत्युक्ते यदि पृथक् पृथक् गणयामः तर्हि किम् 21 प्रत्ययाः सन्ति सु औ जस् अम् औट् शस् इति पृथक् पृथक् 21 सन्ति एकत्र किं करोति सौजसमौक्षष्टाभ्यां बिस् इति 21 प्रत्ययान् युगपत् सः वदति युगपत् विधत्ते ज्ञाप्रातिपदिकात् सौजसमौक्षस् इति विधत्ते तर्हि प्रातिपदिकात् 21 प्रत्ययाः तेन सूत्रेण विहिताः एवं किल तथैव त्यक्तं वा अन्यत् सूत्रं वदति कर्मणि द्वितीया तेन सूत्रेण किं भवति इत्युक्ते 3 प्रत्ययाः विधीयन्ते एकस्मादेव प्रातिपदिकात् यदि कर्मरूपः अर्थः इष्टः तर्हि द्वितीया इत्युक्ते अम् औक्षस् इति 3 तर्हि एकं सूत्रं युगपत् सर्वान् अपि प्रत्ययान् विधत्ते अन्यत् सूत्रं तावत् ते 21 प्रत्ययानां मध्ये त्रीन् प्रत्ययान् अर्थविशेषे पुनः विधत्ते कः भेदः सौजसमोट् इति सूत्रे तावत् कोऽपि अर्थः न निर्दिष्टः प्रातिपदिकात् स्वादयः इत्युक्ते अर्थनिर्देशः न कृतः यदि अर्थनिर्देशः न कृतः तत्र प्रत्ययस्य कः अर्थः इति प्रश्ने अस्माभिः किमुक्तम् अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे इति उक्तम् येषां प्रत्ययानाम् अर्थाः न निर्दिष्टाः ते प्रत्ययाः स्वार्थे भवेयुः स्वशब्दस्य स्वकीय प्रातिपदिकार्थे इत्यर्थः स्वशब्दः स्वकीयपरः स्वकीयशब्दः प्रातिपदिकपरः एवञ्च प्रातिपदिकार्थे प्रत्ययाः तर्हि ज्ञाप्रातिपदिकात् सौजसमोट् इत्यत्र प्रातिपदिकस्य यावन्तः अर्थाः तावताम् अर्थानाम् अभिधाने शक्ताः सन्ति एते 21 प्रत्ययाः इति तस्मिन् सन्दर्भे तस्याम् अवस्थायाम् एवम् अर्थः तदनन्तरं तर्हि पंचकं प्रातिपदिकार्थः इति पक्षं यदि स्वीकुर्मः आलोचयतु पंचकं प्रातिपदिकार्थः इति पक्षं यदि स्वीकुर्मः तर्हि प्रातिपदिकस्य किं प्रवृत्तिनिमित्तमपि अर्थः प्रवृत्तिनिमित्तमपि अर्थः आश्रयः अपि अर्थः लिङ्गमपि अर्थः संख्या अपि अर्थः कारकमपि अर्थः तर्हि षड्विधेषु कारकेषु कर्म अपि अन्यतमं पश्यतु षड् कारकानि सन्ति इत्युक्ते षण्णामपि कारकाणां बोधने षड्विधानामपि कारकाणां बोधने सुप्पप्रत्ययानां शक्तिः विद्यते इति ज्ञातम् अवगतं वा इत्युक्ते सर्वाणि अपि प्रातिपदिकानि सर्वानपि प्रातिपदिकविशेषान्
अभिधातुं कस्य शक्तिः विद्यते सुप्रत्ययस्य शक्तिः विद्यते तर्हि कर्मणि द्वितीया इति किमर्थं यः तावत् सर्वशक्तिसम्पन्नः तस्य तावत् पुस्तककरणे शक्तिः पुनः उत्पादनीया वा सर्वशक्तिसम्पन्नः सः तर्हि षण्णामपि कारकाणां बोधने यदि समर्थाः 21 प्रत्ययाः तर्हि तेषाम् 21 प्रत्ययानां मध्ये त्रयाणां प्रत्ययानां तत्रापि सङ्कोचः सर्वेषां शक्तिः इत्युक्ते त्रयाणाम् एव चयनं किमर्थम् इति षट्सु अर्थेषु शक्तिः विद्यते इत्युक्ते कर्मणि इति एकस्य अर्थस्य ग्रहणं किमर्थम् इति भवति तथापि कर्मणि द्वितीया इति सूत्रम् आरब्धम् एवमस्ति तत्र तदनन्तरम् अन्यत् किं विद्यते द्वेकयोः द्विवचनैकवचने इति सूत्रं विद्यते पञ्चविध अर्थानां मध्ये संख्या अपि अन्यतमः अर्थः प्रवृत्तिनिमित्त आश्रय लिंग संख्याकारकं संख्या तावत् त्रिविधम् एकत्वं द्वित्वं बहुत्वम् इति एवञ्च त्रिविध संख्यायाः बोधनेपि त्रिविध 21 प्रत्ययानां शक्तिः इत्युक्ते एकस्याः संख्यायाः बोधने किं ते न समर्थाः एव तर्हि किमर्थं 21 प्रत्ययानां मध्ये सप्त प्रत्ययान् निर्दिश्य सप्त इत्युक्ते के सु अम् टा ङे ङसि ङस् ङि इत्येवं सप्त सन्ति सप्त प्रत्ययान् निर्दिश्य एते सप्त प्रत्ययाः एकत्वं प्रतिपादयितुं समर्थाः किं भोः एकत्वम् अयं तावत् सर्वशक्तिसम्पन्नः किम् एकत्वप्रतिपादनेन समर्थः अयं तर्हि किमर्थं तथा उक्तं द्विवचनप्रत्ययाः इति अन्ये ते केचन निर्दिष्टाः औट् भ्याम् ओस् किमर्थम् एते इति तत्रापि संशयः एवं बहुवचनविषयेपि एवमस्ति इत्यादेः लस्य तिप्तस्झि तान् एकवचन द्विवचन बहुवचनानि एकशः इत्यादेः एकवाक्यतया तदनन्तरं तदनन्तरं पाठयामि एतदेव इदानीं पाठयामि तदनन्तरं सौजसमूढ इति विहितं किल तान् एकवचन द्विवचन बहुवचनान् एकशः त्रीणि प्रथममध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान् एकशः इति विद्यते प्रथमं विधानकाले तिप्तस्झि सिप्तस्थमिवस्मस् त आतां जथा साथां ध्वमिड्वहिमहिङ् इति उक्तवान् 18 प्रत्ययान् तावत् क्रमशः उक्तवान् पाणिनिः तदनन्तरम् अत्र आगच्छ 18 प्रत्ययाः सन्ति किल तिङः त्रीणि तत्र 18 प्रत्ययानां मध्ये त्रीन् प्रत्ययान् स्वीकुरु तेषां त्रयाणां प्रत्ययानां क्रमशः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति क्रमशः नाम तर्हि तिप्तस्झि प्रथमपुरुषः सिप्तस्थ मध्यमपुरुषः मिप् वस्मस् उत्तमपुरुषः पुनः त आतां च प्रथमपुरुषः था साथां ध्वं मध्यमपुरुषः इड्वहिमहिङ् उत्तमपुरुषः तानि तिङस्त्रीणि प्रथममध्यमोत्तमाः अवगतं वा तर्हि एवं रीत्या शिष्येन विषयः स्वीकृतः तान् एकवचन द्विवचन बहुवचनान् एकशः तानि सन्ति किल कानि इत्युक्ते तानि इति सामान्यनिर्देशः अस्तु ते पुरुषाः सन्ति किल प्रथममध्यम उत्तमपुरुषाः तत्र त्रयः सन्ति किल तेषां क्रमशः तानि एकवचन द्विवचन बहुवचनानि एकशः प्रत्येकं
प्रत्येकम् एकवचनं द्विवचनं बहुवचनम् इति तेषां नाम। तर्हि तिप् एकवचनं, तस् द्विवचनं, जी बहुवचनं, पुनः सिप् एकवचनं, थस् द्विवचनं, थ बहुवचनं, मिप् एकवचनं, वस् द्विवचनं, मस् बहुवचनम्, एवं रीत्या वक्तव्यम्। एतदुभयं तावत् संज्ञासूत्रं। तिप्तस्जि सिप्तस्थ इति तावत् विधिसूत्रं। सौजसमौट् इत्यपि विधिसूत्रं। विधिसूत्रम् अवगतं वा? तिप्तस्जि इति तद्वत् तिप्तस्जि इति सौजसमौट् इति च प्रत्ययविधायकसूत्रद्वयम्। अन्यत् द्वयं तावत् किं संख्यासूत्रं। किं तत्? तान् एकवचनं द्विवचनं बहुवचनानि एकशः सुपस्त्री तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः। सुपश्च इति सुब्विषये अपि एवमेव। सुब्विषये कथं? सौजसमौट् इति उक्तं किल? तानि एकवचन द्विवचन बहुवचनानि इत्युक्तत्वात् सु एकवचनम्, औ द्विवचनं, जस् बहुवचनम्, अम् एकवचनम्, औट् द्विवचनं, शस् बहुवचनम् इत्येवं रीत्या वक्तव्यम्। अवगतं वा? एवञ्च तदुभयं तावत् संज्ञासूत्रं। भवतु संज्ञासूत्रं त्यजन्तु, एतत् पश्यामः। किमर्थं संज्ञासूत्रम् इत्युक्ते किमर्थम् एतत् त्यजन्तु, तदेव किल अत्र विद्यतान् एकजन तदुभयम् अन्यत्र अस्तु। इदानीं तिप्तस्झि इति तिङ्प्रत्ययविधायकसूत्रविषये अपि विचारम् अनन्तरं कुर्मः। सुब्विषये स्वीकरोतु। सुप्रत्ययविषये विधिसूत्रम् एकं, सौजसमौट् इति। तदनन्तरं कर्मणि द्वितीया इति सूत्रं विद्यते। तदनन्तरं द्वेकयोः द्विवचनैकवचने बहुषु बहुवचनम् इति सूत्रमपि विद्यते। यदि सौजसमौट् इति सूत्रेणैव सर्वेषामपि प्रत्ययानां, सर्वेषाम् एकविंशतिप्रत्ययानां, सर्वेषाम् एकविंशतेः प्रत्ययानां द्वित्वप्रतिपादने, बहुत्वप्रतिपादने, एकत्वप्रतिपादने अपि शक्तिः विद्यते, तर्हि तत्र सङ्कोचं कृत्वा, एकविंशतिप्रत्ययानां मध्ये सङ्कोचं कृत्वा एतेषां सप्तप्रत्ययानाम् एकत्वं प्रतिपादयितुं शक्तिः विद्यते। एतेषां सप्तानां प्रत्ययानां तावत् द्वित्वं प्रति, एतेषाम् अवशिष्टानां तावत् बहुत्वप्रतिपादने। किमर्थम् एतत्? यदि सर्वेषामपि षड्विधकारकप्रतिपादने शक्तिः, तत्र त्रीन् प्रत्ययान् आदाय एतेषां त्रयाणां कर्मत्वबोधने शक्तिः इत्येवं रीत्या किमर्थं कथनम् इति प्रश्नः आगच्छति। तदानीं किं फलति? कर्मादेः तत्सङ्ख्यायाश्च वाच्यता लभ्यते इत्यादेः एकवाक्यतया कर्मादेः तत्सङ्ख्यायाश्च वाच्यता लभ्यते। यद्यपि विधानकाले सौजसमौट् इति सामान्यतया अर्थनिर्देशं विना विहितं तेन अस्माकं कः संशयः अस्ति इत्युक्ते सर्वसकलार्थ अभिधाने एतेषां शक्तिः विद्यते इति अस्माभिः यद्यपि प्रथमं चिन्तितं, तथापि तस्य सूत्रस्य कर्मणि द्वितीया इति सूत्रेण तद्वत् द्वेकयोर्द्विवचनैकवचने बहुषु बहुवचनमिति सूत्रेण च एकवाक्यता भवति इति कारणात् अन्यत् तत्सूत्रद्वयं संज्ञासूत्रद्वयं विद्यते किल? किं तत्? द्वेकयोर्द्विवचनैकवचने तन्न तान् एकवचन द्विवचन बहुवचनान् एकशः। तत्सूत्रं केन एकवाक्यतां भजते इत्युक्ते सौजसमौट् इति सूत्रेण एकवाक्यतां भजते। एवञ्च सौजसमौट् इति सूत्रेण एकविंशतिप्रत्ययानां विधानसमये एव सु औजस् सु एकवचनम्, औ द्विवचनं, जस् बहुवचनम्, एकवचनम्, अम् द्विवचनम्, औट् बहुवचनं, शस्
इत्येवं संख्यया सह यतः संख्यासूत्रस्य विधिसूत्रेण सह एकवाक्यता भवति तदनन्तरं तत् सूत्रं साक्षात् न प्रवर्तते कर्मणिद्वितीया इति सूत्रेण सह एकवाक्यतां भजते तत् सूत्रं द्वेकयोर्द्विवचनैकवचने इति सूत्रेण अपि एकवाक्यतां भजते इदानीं कर्मणिद्वितीया द्वेकयोः द्विवचनैकवचने इति सूत्रद्वये तत्र यदि एकस्य सूत्रस्य प्राधान्यं तदानीम् अन्यत् सूत्रम् अप्रधानं भवति तर्हि कर्मणि एकं सूत्रं स्वीकरोमि बहुषु बहुवचनम् इति स्वीक्रियतां बहुषु कर्मणि द्वितीया बहुवचनम् अवगतं वा किं सूत्रं बहुषु बहुवचनम् इति सूत्रं तत्र सूत्रे बहुषु इति पदं विद्यते बहुवचनम् इत्यपि पदं विद्यते बहुषु बहुवचनम् इति कर्मणि द्वितीया इति सूत्रं विद्यते कर्मणि द्वितीया इति सूत्रं विद्यते कर्मणि इति अर्थनिर्देशः द्वितीया इति शब्दनिर्देशः बहुषु इति अर्थनिर्देशः बहुवचनम् इति शब्दनिर्देशः शब्दस्य शब्देन अन्वयः अर्थस्य अर्थेन अन्वयः तत्र बहुषु कर्मणि इति तयोः अन्वयः द्वितीया बहुवचनम् इति तयोः अन्वयः तत्र बहुषु कर्मणि इत्यत्र यदि कर्मणि इत्यस्य प्राधान्यं तर्हि बहुषु इत्यस्य अप्राधान्यं कथम् अन्वयः स्यात् बहुत्वविशिष्टे कर्मणि द्वितीया बहुवचनं भवति द्वितीया बहुवचनं नाम किम् इत्युक्ते तत्र शस् विद्यते किल तदेव द्वितीया बहुवचनम् एवं च इदानीं कर्मणि द्वितीया इति सूत्रम् इति प्रधानं तर्हि तत्र सूत्रे बहुषु बहुवचनम् इति सूत्रम् एकवाक्यताम् आपन्नं विद्यते तेनैव सूत्रेण सौजसमौट्षस् इति सूत्रमपि एकवाक्यताम् आपन्नं विद्यते सौजसमौट् इति सूत्रम् उपकर्तुमेव संज्ञासूत्रं तेन एकवाक्यताम् आगतं विद्यते किं संज्ञासूत्रं किं तान् एकवचन द्विवचन बहुवचनानि एकशः इति सूत्रम् एकवाक्यतां तर्हि मिलित्वा कः अर्थः इत्युक्ते प्रथमम् अर्थः स्वीक्रियतां बहुत्वविशिष्टे कर्मणि वाच्ये कथं बहुत्वविशिष्टे कर्मणि वाच्ये द्वितीया बहुवचनं शस् भवति द्वितीया बहुवचनं शस् भवति इत्युक्ते घटान् पश्य इत्यत्र घटः कथम् अस्ति कर्मकारकं विद्यते कीदृशं कर्म इत्युक्ते बहुत्वविशिष्टं कर्म विद्यते बहुत्वविशिष्टं कर्म प्रतिपादयितुं द्वितीया बहुवचनं शस् भवति द्वितीया इति संज्ञा बहुवचनम् इति संज्ञा शस् नाम सौजसमोक्षस् इति सूत्रेण शस् इति प्राप्तम् एवं रीत्या घटान् इत्यादि रूपाणां सिद्धिः भवति अयम् एकः अंशः उक्तः एवं बहु वक्तव्यं विद्यते सुविषयेपि भवति तान् एकवचन द्विवचन बहुवचनान् एकशः इति विद्यते किल सूत्रसङ्ख्या का सुपः तदनन्तरं सूत्रम् अवगतं वा शृणु तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तान् एकवचन द्विवचन बहुवचनान् एकशः सुपः तिङां त्रिषु एकवचनादिसंज्ञाः विहिताः सम्प्रति सुपां त्रिकेषु विधीयन्ते सुपश्च त्रीणि त्रीणि पदानि एकशः एकवचन द्विवचन बहुवचन संज्ञानि भवन्ति सुपः इति सूत्रं विद्यते उभयत्र तदनन्तरं विभक्तिश्च अवगतं वा यदि अन्यथा वक्तव्यं तर्हि आगच्छति
इदानीम् अस्मिन् पक्षे कर्मरूपस्य अर्थस्य प्राधान्यं करणविषये अपि एवमेव एकत्वविशिष्टे कर्मणि वाच्ये द्वित्वविशिष्टे कर्मणि वाच्ये बहुत्वविशिष्टे कर्मणि वाच्ये इत्येवं एवं कर्मादि अर्थस्य प्राधान्यं यदि वचनस्य प्राधान्यं तर्हि कर्मनिष्ठ एकत्वे वाच्ये कर्मनिष्ठ द्वित्वे वाच्ये कर्मनिष्ठ बहुत्वे वाच्ये करणनिष्ठ एकत्वे वाच्ये द्वितीया कर्म तृतीया एकवचनं तृतीया बहुवचनं तथा वक्तव्यम् एवञ्च अर्थयोः उभयोः मध्ये एकस्य विशेष्यत्वम् अन्यस्य तावत् विशेषणत्वं तथा यदि कारकं विशेष्यं भवति तर्हि संख्या विशेषणं भवति यदि संख्या विशेष्यं भवति तर्हि कारकं विशेषणं भवति एवं द्वेधा अपि अर्थः वक्तुं शक्यते एवं तिङ् विषयेपि एवमेव सुविषये मया एवम् उक्तं कः श्रमः इत्युक्ते सूत्राणि पृथक् पृथक् सन्ति सम्पूर्णतया सुपप्रत्ययानाम् एकविंशतेः अपि सम्पूर्णतया युगपत् विधायकं सूत्रमस्ति तिङ्प्रत्ययानाम् अष्टादशानां युगपत् विधायकं सूत्रमस्ति तदनन्तरं समुच्चित्य तत्र त्रयाणां प्रत्ययानां विधायकं सूत्रं पृथक् पृथक् अस्ति त्रयाणां प्रत्ययानां मध्येपि एकैकस्य प्रत्ययस्य एकवचनं द्विवचनं विधायकं सूत्रमपि अस्ति तर्हि कथं वा एतेषां प्रवृत्तिक्रमः कथं गच्छन्तु इति यदि प्रांशुपालाः वदेयुः तर्हि सर्वेपि गच्छेयुः मास्तु मास्तु प्रथमवर्षीयाः एव गच्छन्तु इत्युक्ते पुनः एकं वाक्यं प्रयोक्तव्यं तर्हि प्रथमवर्षीयाः तत्र किं सेक्षन् तावत् 5 सेक्षन्स् सन्ति सर्वेपि प्रवृत्ताः न न न बी सेक्षन् एव गच्छतु इति बी सेक्षन् मध्ये तावत् तत्र 6 छात्राः सन्ति न न 10 एव छात्राः एवं रीत्या क्रमशः तावत् फिल्टर् करणीयं किल तत् कथं फिल्टर् इति तत्र पक्षः विद्यते इदानीं द्वौ पक्षौ प्रदर्शितौ सुप् विषये एवं रीत्या एव तिङ् विषयेपि तत् त्यजामि अहम् इदानीं तिप्तस्जि तान्येकवचन इत्यादेः एकवाक्यतया कर्मादेः तत्संख्यायाश्च वाच्यता लभ्यते इदानीं किं जातम् एतावता अयं वस्तुतः अयं विचारः लघुशब्देन्दुशेखरे आगच्छति प्रकृते अयम् अनेन किं लाभः कः लाभः इत्युक्ते आम् तर्हि कर्मणि द्वितीया इति किल लभ्यते तर्हि धर्मिणः प्राधान्यं विद्यते धर्मी एव वाच्यः इति लभ्यते कर्मनिष्ठ एकत्वे वाच्ये इत्युक्ते एकत्वं नाम किं संख्यायाः वाच्यत्वं लभ्यते एवं च कारकस्य संख्यायाश्च वाच्यत्वं विद्यते इत्यत्र इदं प्रमाणम् इति तावत् दर्शयति तावदेव तावानेव अंशः अत्र उपयोगी विद्यते अवगतं वा पुनः एकवारं पठामि तथा हि सौजसमौट् कर्मणि द्वितीया इति द्व्येकयोर्द्विवचनैकवचने इत्यादेः लस्य तिप्तस्झि तान् एकवचन द्विवचन इत्यादेः एकवाक्यतया कर्मादेः तत्संख्यायाश्च वाच्यता लभ्यते तथा तन्नियमश्च द्विविधो लभ्यते तन्नियमः इदानीं किमुक्तं प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति उक्तं किल कथं नियमः इति नियमस्वरूपं प्रदर्शयति द्वितीया कर्मण्येव तृतीया करणे एव इत्येवमादिः शब्दनियमः द्वितीया कदा भवति कर्मणि एव भवति कर्मरूपे अर्थे वाच्ये एव द्वितीया भवति अन्यत्र द्वितीया न भवति नियमः कस्य नियमः क्रियते शब्दस्य विभक्तिप्रत्ययस्य नियमः द्वितीया कर्मण्येव तृतीया करणे एव चतुर्थी सम्प्रदाये एव इत्युक्ते शब्दनियमः अर्थनियमः कथं कर्मणि द्वितीया एव कर्मणि
कर्मणि द्वितीया एव इत्युक्ते अयं कीदृशः नियमः अर्थनियमः कः अर्थः यदा द्वितीया प्रयुज्यते तदा कर्मरूपः अर्थः एव बोध्यः यदा तृतीया प्रयुज्यते तदा करणरूपः अर्थः एव बोध्यः कस्य नियमः अर्थस्य नियमः अयं कश्चन उपायः संक्षिप्य इदानीं नियमः इत्युक्ते उभयोर्मध्ये पश्यतु तत्र द्वौ स्तः एकस्य पदार्थस्य अन्येन पदार्थेन सह सम्बन्धः अस्ति तत्र इदानीम् एवं स्वीक्रियतां प्रथमः पदार्थः द्वितीयः पदार्थः इति स्वीक्रियतां द्वितीयपदार्थस्य प्रथमपदार्थेन एव प्रथमपदार्थेन सहैव सम्बन्धः अस्माकम् इष्टः द्वितीयपदार्थस्य प्रथम इतरपदार्थैः सह सम्बन्धः न इष्टः परन्तु प्रथमपदार्थस्य द्वितीयपदार्थेनापि सह सम्बन्धः अस्तु तृतीयादिपदार्थैः सह अपि सम्बन्धः अस्तु नाम तत्र अस्माकं चिन्ता नास्ति अवगतं वा द्वितीयपदार्थस्य प्रथमपदार्थेन सहैव सम्बन्धः द्वितीयपदार्थस्य प्रथम इतरपदार्थैः सह सम्बन्धः न स्यात् इत्युक्ते कस्य नियमः भवति द्वितीयस्य एव नियमः एवञ्च नियमशब्दस्य कः अत्र अर्थः इत्युक्ते अन्यत्र सम्बन्धाभावः एव नियमः एवमस्ति यदि एतादृशः अर्थः इष्टः तर्हि किं कर्तव्यं यस्य नियमः इष्टः तद्भिन्नशब्देन सह एवकारः प्रयोक्तव्यः अयं लघुः उपायः यस्य नियमः इष्टः इत्युक्ते यः पदार्थः उद्देश्य भिन्नपदार्थेन सह सम्बद्धः न स्यात् इति अस्माकम् इष्टं तर्हि तद्भिन्नपदार्थेन सह एवकारः प्रयोक्तव्यः वदामि रामः उत्तमः इति वदामि रामः इति कश्चन पदार्थः उत्तमत्वम् इति कश्चन पदार्थः उत्तमत्व रामयोः मध्ये सम्बन्धः इष्टः मम एवम् इच्छा अस्ति उत्तमत्वम् इति कश्चन पदार्थः लोके प्रसिद्धो विद्यते किल तस्य पदार्थस्य रामेण सह एव सम्बन्धः रामभिन्नपदार्थैः सह सम्बन्धः नास्ति एवञ्च रामात् भिन्नः कोऽपि उत्तमः नास्ति इति वक्तव्यं परन्तु रामे उत्तमत्वमपि विद्यते शूरत्वमपि विद्यते बुद्धिमत्वमपि विद्यते रामस्य बहुभिः गुणैः सह सम्बन्धः अस्ति तत् स्वीक्रियते परन्तु उत्तमत्वस्य गुणस्य रामेण सहैव सम्बन्धः इष्टः उत्तमत्वं तद्भिन्ने कुत्रापि न दृश्यते इत्येवं यदि अर्थः इष्टः तर्हि द्वयोः तर्हि कस्य नियमः अस्माकम् इष्टः उत्तमत्वस्य नियमः इष्टः तर्हि तद्भिन्नः शब्दः किल तत्र एवकारः प्रयोक्तव्यः राम एव उत्तमः ஏவஞ்ச தென்னை மரத்தில் தேன் கொட்டினா பனைமரத்தில் இதெல்லாம் நான் பசங்களுக்கு நடத்தியிருக்கேன் ஆனால் அவங்களுக்கு புரியல சொல்லியிருக்கேன் அவங்க தென்னை மரம் தான் மனசில் ஏறிட்டே தவிர இந்த விஷயம் விட்டு போச்சு அவங்களுக்கு தென்னை மரத்தில் தேன் கொட்டினா பனை மரத்தில் நெறி கட்டுவாள் ஏதோ ஒரு பழமொழி அது மாதிரி ஏவகாரः ஏன शब्देन सह प्रयुज्यते तद्भिन्न शब्दस्य पदस्य यः अर्थः सः अर्थः नियमितः भवति तस्य अर्थस्य एवकार घटित पदार्थ भिन्न पदार्थेन सह संबंधः व्यावर्त्यते अन्य योग व्यवच्छेदः किं नाम अन्य योग व्यवच्छेदः उत्तमत्वस्य रामात् यः अन्यः तेन यः योगः सः योगः व्यवच्छिद्यते इत्यर्थः अन्य योगे डैरी मध्ये एतस्य हस्ताक्षरं करणीयं
कृतं वा भवतु अन्ययोगव्यवच्छेदः एवञ्च सत्यम् एवकारेण किं क्रियते इत्युक्ते अन्ययोगव्यवच्छेदः क्रियते स्वघटित पदार्थ भिन्न पदार्थेन सह विधेय योग व्यवच्छेदः रामः उत्तमः इत्यत्र रामः उद्देश्यः उत्तमः इति विधेयः अवगतं वा रामः एव उत्तमः इत्युक्ते एवकारघटितः कः इत्युक्ते रामः एवञ्च स्वघटितपदार्थः कः इत्युक्ते दाशरथिः तद्भिन्नपदार्थः इत्युक्ते लक्ष्मणः इति स्वीक्रियताम् तद्भिन्नपदार्थेन सह विधेययोगः विधेयस्य उत्तमत्वस्य योगः व्यवच्छिद्यते एवञ्च लक्ष्मणः न उत्तमः राम एव उत्तमः अन्ययोगव्यवच्छेदः इति नाम अवगतं वा एवञ्च कर्मणि एव द्वितीया इत्युक्ते कस्य नियमः द्वितीयायाः नियमः द्वितीया कर्म भिन्ने अर्थे न प्रवर्तेत शब्दनियमः कर्मणि द्वितीया एव इत्युक्ते अर्थनियमः यत्र द्वितीया विद्यते यत्र द्वितीया नास्ति द्वितीया भिन्ना विभक्तिः विद्यते तत्र कर्मकारकम् अर्थत्वेन नान्वेति इति नियमः अर्थनियमः च शब्दनियमः अर्थनियमः इति एवं रीत्या भवति तद्वदति तथा तन्नियमश्च द्विविधो लभ्यते तन्नियमः फलति तन्नियमः द्विविधः भवति द्वितीया कर्मण्येव तृतीया करणे एव इत्येवमादिः शब्दनियमः कर्मणि द्वितीया एव करणे तृतीया एव इत्येवम् अर्थनियमश्च उभयतापि सिद्धनियमविरुद्धं लक्षणादि एतदनन्तरं पाठयामि।